नमो नमः। अद्य सप्तचत्वारिंशत् प्रसङ्गस्य कार्यसूची अस्ति। चित्रस्य वर्णनं कुरु। तदनन्तरं नमितायाः निमित्ताः। तदनन्तरं सीमा महोदय यापि किञ्चित् वक्तुम् इच्छति गणेशस्य उपरि। अन्तिमे प्रश्नमञ्चः। अत्र मेण्टी क्विज़् अस्ति। अस्तु, तर्हि आरम्भं कुर्मः। चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु, तस्मिन् विषये 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं परिणामयतु। कोऽपि आगच्छति? एकनिमिषम्। दृश्यते वा? अस्तु। नमस्ते महेन्द्र महोदय। चित्रस्य वर्णनं कुरु अस्ति। 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं समर्पणं करणीयं। कः प्रथमं गन्तुम् इच्छति? अत्र प्रथमचित्रं नमितायाः रचितम् अस्ति। नमितया रचितम् अस्ति। धन्यवादः। अहं वदामि वा? अहं प्रथमचित्रस्य उपरि वदामि। अत्र 3 वानराः सन्ति। तथा फलानि सन्ति। कदलीफलानि सन्ति, द्राक्षाफलानि सन्ति, तथा इतोपि नारङ्गफलानि अपि सन्ति। वानराः फलानि खादन्ति सन्ति। खादन्ति सन्ति। शतृशानिच् प्रत्यय वा? आम्, खादन्ति। खादन् एकवचन, बहुवचनमध्ये खादन्तः। खादन्तः सन्ति। अग्रे अहं कः? द्वितीयचित्रं शृणोमि। तत् शिवस्य परिवारस्य एकचित्रमस्ति। 3 देवाः तत्र सन्ति। पृष्ठः पर्वतम् अस्ति। अहं मन्ये हिमालयपर्वतम् इति। विस्फोटः किमर्थं नमिता महोदय? क्रैकर्स्। अस्तु, गणेशचतुर्थी कारणार्थम्। अस्तु। क्षम्यताम्। गणेशपेण्डाल् अस्ति। विसर्जनम् अस्ति अद्य वा? तृतीयदिनं वा अद्य? अस्तु। मम गृहे परश्वः करिष्यामः। मम गृहे तु प्रथमदिने बहु जनाः तादृशमेव करिष्यन्ति। मूर्त्याः भवान् गृहे अपि स्थापनं भवति वा महोदय? आम् आम्। अस्तु अस्तु। किमर्थं दक्षिणभारते गृहे केवलं पूजा एव भवति। विसर्जनार्थं मूर्त्याः स्थापनं तु उत्तरभारते, महाराष्ट्र, उत्तरकर्णाटके बहु भवति। अहं चित्रं प्रेषयामि। सामूहिक स्थाने भवति, किन्तु गृहे गृहे तु नास्ति भवति।
अहं चिन्तितवान् गृहे अस्ति इति। स्थापना नास्ति वा महीन्दन् महोदय? भवतः गृहे न एतदं नास्ति महोदय। ओ तत्र पूजा केवलं ते- पूजा। पूजा केवलं पूजा। आम् मम पूजाविधानं गृहे अपि मम गृहे अपि केवलं पूजा स्थापनं ओ हरिद्रा कुङ्कुमं स्वीकृत्य तस्य विसर्जनं तद्दिनमेव भवती करोति किम्? आम् विसर्जनमेव न करोति कुर्वन्ति स्थापना न भवति, मूर्त्याः हम्म, स्थापना भवति विशिष्टरूपेण। ओ रूपेण इत्युक्ते पारम्परिक दृष्ट्या सर्वत्र सर्वेषां गृहे केवलं पूजा अभवत्। तर्हि लोकमान्य तिलक सः इदं कार्यं आरब्धवान्। हा परन्तु गृहे अहं चिन्तितवान् गृहे पूर्वमेव आसीत्, परन्तु लोकमान्य तिलकः तद् बृहत् कृत्वा वीथ्यामपि स्थापना कर्तुम् आरम्भं योजनां दत्तवान् स्वतन्त्रता कारणार्थम् इति अहं जानामि। वाट्सप् मध्ये प्रेषितवती, पश्यतु। ओ चत्वारः चित्राणि। ओ अस्तु। क्षम्यतां महीन्दन् महोदय, भवान् कति वाक्यानि उक्तवान्? 3 वाक्यानि। 3 वाक्यानि उक्तवान् वा? ओ क्षम्यताम्। ओके, अग्रे। अग्रे कः अथवा अग्रे का? सीमा महोदय वदतु किम्? कस्मिन् चित्रे भवती? चत्वारः अस्ति। अस्तु, दृश्यते वा? शेर् करोतु, दर्शयतु। न अधुना अहं दर्शयितुं न शक्नोमि महोदय। अस्तु अस्तु अस्तु। अहं ग्रूप् मध्ये प्रेषयामि। एवं वा? हा अस्तु। अहम् एकं कार्यं करोमि। अधुना दृश्यते वा? हा, एवमेव करोमि। दृश्यते खलु? न वा? चित्रस्य वर्णनं कुरु इति दृश्यते। ओ अहं पुनः पीपीटी चाट् मध्ये स्थापयतु। अहं कृतवान्। इदानीं चाट् मध्ये। तद् कर्तुं ओके, लीव् इट्। अग्रे गच्छतु। अस्तु कार्यक्रमे। हा, नमिता महोदय भवती उक्तवती वा? अहं प्रथमचित्रस्य वर्णनं करोमि। 3 वानराः सन्ति। ते कूर्दन्ति, ते जम्प् कूर्दन्ति। फलानि सन्ति। एक्चुअली एतत् फ्रूट् केक् अस्ति। ओ केक् मेड् आफ् फ्रूट्स्। अपूप पिष्टकः। So the लालित्यः भागं watermelon अस्ति. The big red part watermelon अस्ति. Then above that ऊर्ध्वभागे pineapple स्थापितं. Pineapple इत्युक्ते किम्? अहं न जानामि। अनानास किमपि? अनानास, oranges, strawberry. ऑरेंज इत्युक्ते नारङ्गः। नारङ्गाः, द्राक्षाः, कृष्णवर्णद्राक्षाः च अपि च हरितवर्णद्राक्षाः च सन्ति। वानराः तु अतीव हैप्पी। लेट् मी लुक् इट्। सन्तुष्टः। Santushta is satisfied, I think. No, it can be used for that also.
ओके सुखिनः सन्ति सुखी सन्ति आनन्दित सन्ति आनन्दिताः सन्ति प्रफुल्लित आनन्दित we can प्रफुल्लिताः सन्ति एवमेव अस्तु अहं तृतीयचित्रस्य उपरि वर्णनं करोमि वास्तविकतया एतत् चित्रं पेपर् बोट् नाम संस्थायां रचयितः नमो नमः मालती महोदय अत्र बाल how to say memory or rather it is nostalgia इत्युक्ते Smriti, no? What good Smriti? हाँ Smriti type something. Smriti. बालस्मृति विषये केचन चित्राणि ते रचितवन्तः अत्र स्मरतु यदा अध्यापिका मुद्रिका प्रेषयति प्रसन्नता कथम् आसीत् इति स्मरतु इति चित्रम् अतः विद्यालये एका बालिका प्रथमस्थानं स्वीकरोति तद् वर्णितम् अस्ति तत्र छात्राः सन्ति ते सर्वे करताडनं कुर्वन्ति अस्तु मालती महोदय भवती अपि एकं चित्रं चिनोतु द्वितीयचित्रम् अस्तु शिवपार्वती तस्य पुत्रः गणेशः अस्ति चित्रमध्ये शिवपार्वती तस्य पुत्र समेत अस्ति कार्तिकेयन् नास्ति Bhumi goes round the Bhumi. भूम पृथ्वीं परितः पृथ्व्याः गतवन्तः that's why he's missing, no? तत् कारणेन सः अत्र नास्ति तत् कारणेन सः चित्रमध्ये नास्ति तस्य कारणेन वा सीमा महोदय तस्य कारणेन वा तेन कारणेन वा I missed the what she said. What's the reference? No, that's the reason he's not there. So will it say tasya karanena uska he is going around the earth tasya karanena चित्रं मध्ये कार्तिकेयन् अस्ति विनायकः तस्य पिता माता he goes around, you know, and then he says that is the world. That's what I want to say. Oh, okay. माता पितुः परितः भ्रमणं कृतवान् भ्रमणं कृत्वा वदति कि माता पिता मम भूमि अस्ति इति उक्त्वा सः परिक्रमा कृतवान् अस्तु सः परिक्रमा कृतवान् धन्यस्मि मालती महोदय धन्यवादः अग्रे गच्छामः अस्तु नमितायाः निमित्ताः धन्यवादः नमस्ते सर्वेभ्यः अहं गणपतेः विषये वदामि
अहं मम स्क्रीन् शेर् करोमि। अधुना अहं गणपतेः असामान्यनामानि अस्मिन् विषये प्रदर्शयामि। फस्ट् वन् अमितः। मा धातु, माति क्रियापद, ता प्रत्यय मिता मीन्स् टु मेजर्, अमितः मीन्स् इम्मेजरेबल्। द्वितीयः प्रमोदः। प्र उपसर्ग, मुद् धातु, मोदति, क्रियापद मोदति। प्रमोदः मीन्स् टु गिव् एन्जायमेंट टु अदर्स। अवनीशः, अवनी प्लस ईशः, सो ईश धातु, इष्टे, so that is I think kriyapada, ishta, ishte, master of the earth. Kavishah, kavinam ishah, excellence in poetry. Ekaksharah, om, that is the single letter om, parabrahma swarupi. Kshar dhatu, ksharati kriyapada. Akshara, akshara means non-perishable, permanent and shashvata. So some unique names aham अन्वेषणं कृत्वा अहं प्रदर्शितुम् इष्टवती। ओके, नेक्स्ट टॉपिक पंचमुखी गणपति। सर्वे, everybody must have heard of other kinds of ganapati, but this is one of the ganapati प्रख्यातः गणपति, पंचमुखी गणपति। ओके, पंचमुखी गणपति गणपतेः पंचमुखानि प्रतिनिधित्वं करोति, that is it represents। प्रत्येकमुखं भिन्न भिन्न दिशः प्रतिनिधित्वं करोति। प्रत्येकशिरः पंचकोशाणां प्रतीकम् अस्ति। फर्स्ट कोशः अस्ति अन्नमयकोशः, मनुष्यस्य शारीरं प्रति संकेतं करोति। द्वितीयः प्राणमयकोशः, जीवनस्य श्वासे नाडी चक्राणि कुण्डलिनी च संकेतं करोति। मनोन्मयकोशः, मनसः ऊर्जां प्रतिभासयति, that is it shows, it represents। विज्ञानमयकोशः, बुद्धेः स्तरं संकेतं करोति, इंटेलेक्ट। देन् आनन्दमयकोशः, नित्यं चित्तस्य केन्द्रम् अस्ति, that is eternal center of consciousness, नित्यं चित्तस्य केन्द्रम् अस्ति। योगा अनुभवस्य सर्वोच्च स्तरम् अस्ति। पंचमुखी गणपति नकारात्मक चिन्तनानि निष्कासयितुम् अत्यन्त शक्तिमान् अस्ति। एतत् चित्रं, that is its photo, पूर्वदिशि गृहे अथवा कार्यालये स्थापितं चेत् अद्भुतं कार्यं करोति, इदं समृद्धिम् आनयति। पंचमुखी गणपतेः पूजनं कृत्वा भक्ताः आनन्दमयकोशं प्राप्नुवन्ति। अस्माकं शरीरे पंच इन्द्रियाणि सन्ति, दृष्टि, गन्ध, स्वाद, स्पर्श, श्रवण च। पंचतत्त्वानि अपि सन्ति, पृथ्वी, जल, अग्नि, वायु, आकाश च। एषु पंचेषु विघ्नानि यः निष्कासनं कर्तुं शक्नोति सः पंचमुखी गणपति अस्ति। ओके, सो नेक्स्ट, लोके गणेशस्य सर्वाधिक उच्चतमा प्रतिमा, सो वर्ल्ड्स टॉलेस्ट गणपति, सो कुत्र अस्ति गेस् करोतु। अहं तदनन्तरे वदिष्यामि। अहम् ऊहां करोमि, एतत् भारतदेशे नास्ति। थाईलैंड वा? थाईलैंड मध्ये अस्ति। So easily you said. सीमा महोदय बहु विषयानि ज्ञातवती, नाट् ज्ञातवती, जानाति। सोशल मीडिया मध्ये डूम स्क्रोलिंग कर्तुं समये दृष्टवती। ओके, लिटिल बिट अबाउट डूम स्क्रोलिंग इत्युक्ते निरन्तरं परिशीलनं वा? न निरन्तरं निरर्थकं स्क्रोलिंग। अस्तु। ओके, सर्वाधिक उच्चतमा प्रतिमा अस्मिन् लोके थाईलैंड मध्ये
I don't know the pronunciation, but still Chacho Ingsao प्रान्तस्य मध्ये अस्ति. एषा प्रतिमा 39 meters उत्तमा अस्ति. 2012 मध्ये निर्मितम् अस्ति. 854 ताम्रभागाः, that is pieces of, I think tamra means Tamara is copper. copper. Tamara is copper. Copper, okay. प्रतिमायां सन्ति. एषा प्रतिमा बैंक् पकोंग नद्याः समीपे अस्ति. पिटक चाले उम्लाओ अस्याः शिल्पकारः अस्ति. सः एव वदति प्रतिमायाः चतुरहस्ताः सन्ति. प्रत्येकहस्ते इक्षुदण्डं, that is sugarcane, पणसं, jackfruit, कदलीफलानि, आम्रफलानि च सन्ति. इमानि फलानि वृद्धिम् अपि च आशीर्वचनं संकेतं कुर्वन्ति. Prosperity and blessings. प्रतिमायाः ऊर्ध्वभागे ओम चिह्नम् अस्ति. तत् चिह्नं गणेशस्य रक्षकपात्रं स्मारयति. So role as a protector. चाचो एंग्साउ प्रान्तस्य मध्ये एकाधिक, that is one more, गणेशस्य प्रतिमा अस्ति. विश्रांति गणपति, रिक्लाइनिंग गणपति, वाट्समन रत्नरं मध्ये अस्ति. एताः प्रतिमाः गणेशस्य प्रति थाईलैंड जनानां भक्तिं प्रदर्शयन्ति. धन्यवाद. Oh, and one more thing. Okay, this is over, but अहं किञ्चित् शेयर कर्तुम् इच्छामि. कृपया करोतु. सीमा महोदय, यदि भवती अपि शेयर कर्तुं शक्नोति चेत् भवत्याः पुटे शेयर करोतु. अहं पीपीटी शेयर करोमि खलु, परन्तु भवती यदि शेयर करोति चेत् यथा नमिता महोदय कृतवती, भवती अपि एव्रिडे संस्कृतं प्रदर्शयितुं शक्नोति. प्रयत्नं करोमि. सो किम् अहं वक्तुम् इच्छामि इति, परह्यः, that is day before yesterday, अहम् एकं हेरिटेज रिसोर्ट गतवती. हेरिटेज सनातन धर्म हेरिटेज रिसोर्ट गतवती. तत् तस्य नाम अस्ति ओंकार कलाकुटीर. तत् मार्गे अस्ति वा? क्षेत्रे मागडी एरिया मध्ये क्षेत्रे अस्ति. very beautiful and it is worth a visit. So aham some photos प्रदर्शयितुम् इच्छति. भावचित्राणि. महेन्द्रन् महोदय, अग्रिम शनिवासरे अथवा तत् अग्रे यदा अवसरः भवान् प्राप्नोति, यदा भवान् पर्यटनविषये प्रदर्शयति, अहमपि करोमि. अस्तु? न अवगतं महोदय, पर्यटनं विषये किं? Your travel, you've also traveled, no? When you share, I'll also share. अस्तु अस्तु. Oh, okay. मयूरः. So एतद् रियल पीकॉक अस्ति. सः रियल पीकॉक अस्ति. These are some photographs. Sculptors from Orissa. Orissa तः sculptor शिल्पकाराः ओद्र प्रदेशस्य शिल्पकाराः आगत्य रचितवन्तः. ओरिस्सा इत्युक्ते ओद्रप्रदेशः वा? ओद्र नाम ओडिशा. ओद्र. Full of greenery, very beautiful. So I am recommending this place to everyone. Please go once. Day visit also is okay. Overnight stay is also possible. Very beautiful, and they give a tour of the whole heritage resort, and food and everything is available. Food is भोजनमपि सम्यक् वा? सम्यक्. अहं यदि भोजनं सम्यक् अस्ति चेत् अहं अवश्यमेव गच्छामि. So Magadi मध्ये, and in the morning they take for a small trek also. प्रातः काले
अटनमपि ते अटनार्थं नेतुं नेतुं नो. How would you say take you for a trek? Take you for a walk. ते नेयन्ति वा? काव्य महोदय, भवती परीक्षा दत्तवती खलु? वदतु वदतु. अहं सम्यक् न लिखितवती. ते स्वीकृत्य गच्छन्ति. हा? ते अटनार्थं स्वीकृत्य गच्छन्ति. अटनार्थं स्वीकृत्य. ओके. नः ठीक है. ओके, नो प्रॉब्लम. अहं चिन्तयित्वा वदामि. विहाराय Nayati, no. Taking. नयन्ति और Okay, so it's a very beautiful place. Please go if you get the time. I will send the link also. Please go. अस्तु. हा, कृपया www.menti.com गत्वा 34293418 नुदतु. कृपया निवेश इत्युक्ते एंटर in संस्कृतम्, enter for a computer device. So कृपया 34293418 इति निवेशयतु. अथवा यदि फोन दूरवाणी अस्ति चेत् दूरवाणी QR कोड मध्ये कूटसंकेत इत्युक्ते कोड. सो कोड प्रयोजनं करोतु. अवगतम्? अस्तु. अहं तस्मिन् सन्दर्भे मेंटी आरम्भं करोमि. अहम् अन्ते गतवती. You are all set. Okay. प्रथम प्रश्नः दृश्यते वा? आम्. एकनिमिषम्. अहं स्क्रीन् शेर् अस्तु. अहम् उत्तरं दत्तवती वा? न not yet. अन्यजनाः? आम्, अहं दत्तवती. एकं कार्यं करोमि. Is it majority wins? No. No, न महोदय. No, you are showing what others are putting real time. आम्, अहम् अन्यविषयं प्रेषयामि. अहम् एकं कार्यं करोमि. अहमपि जाइन करोमि. एकनिमिषम्. अस्तु, अधुना अहं पुनः शेर् करोमि. दृश्यते वा? दृश्यते. अस्तु. Why don't you just go from question to question and then show all the answers? अहं तदेव करोमि.
Okay, everyone has attempted, no? Ah. No, I only see 3 Yes, people have attempted. अहं लाग् औट् अभवम्. अस्तु, वास्तविकतया उत्तरम् अस्ति वराहः अपि समीचीनं, मकरः अपि, बॉसम् अथवा लैप् अपि. द्वितीयप्रश्नः दृश्यते वा? आम्. उपधानानि कुत्र सन्ति? मञ्चे. कृपया नुदतु. You need to click. अत्र अस्ति वा? There's nothing which comes for clicking, no choice. You are you doing it on phone or on screen? Phone. Phone, then use your finger and then touch. The thing will change. See, do you see this? Malti Mahoday, do you see? The pointer can change. Okay, एकम्. अहं कृतवती. चत्वारः जनाः कृतवन्तः. काव्य महोदय, भवती कर्तुं न शक्नोति किम्? आम्, अहं कृतवती. परन्तु 4 जनाः एव कृतवन्तः. अहं तु लॉग इन् न कृतवती. I missed it. Can you try now? 34293418 महोदय. How do I get there? Just go to www.menti.com. Menti.com. Okay, I'm there. अग्रे? तत्र गत्वा 34293418 इति टाइप करोतु. 3429 3418. 3429 3418. आम्. कृतवती वा? इदानीं क्लिक् करणीयं वा? उपधानं मञ्चस्य उपरि अस्ति. सबमिट्. कृतवती वा? अधुना दृश्यते, परन्तु अधुना 7 जनाः दृश्यते. अन्य कोऽपि आगतः वा? कोऽपि बाधा नास्ति. उपधानानि अत्र सन्ति, बाय द वे. अस्तु, अग्रे गच्छामः वा? मल्लिका पुष्पम् अन्यैः कैः नामैः ज्ञायते? Is this the question all of you are seeing? ग्रीष्मभवा वा, सुकुमारी वा, भद्रवल्ली वा, कामकान्ता, वनचंद्रिका, वार्षिकी. By the way, I think एतत् multi choice अस्ति. You can select more than one. 3 जनाः एव दत्तवन्तः अधुना पर्यन्तम्. हम पुनः क्षम्यताम्. That was by Krishna's mouth. अस्तु. वास्तविकतया उत्तरम् अस्ति ग्रीष्मभवा अपि सम्यक्, सुकुमारी अपि, वार्षिकी अपि, वनचंद्रिका
कामकान्ता भद्रवली एतानि सर्वाणि मल्लिकायाः अन्यनामाः सन्ति। अग्रे गच्छामः। Can we guess why it is Grishma Bhava? I think is because it comes in Summer. summer. Yes. Ah. Varshiki is I think again because during rains, I'm assuming. Okay. And Vanachandrika, white, I think in the forest it Yeah, is like a forest moon. is It's a forest in the moon. Ramakanta must be smell. Yes. Kanta is smell. Okay. I don't know. Bhadravalli. Sukumar. Sukumari is beautiful woman. So I guess from that. Astu. Agre gachhama va? Okay. कुमुदा पुष्पं कुत्र अस्ति इति चिनोतु। ओ किमर्थं पार्टिसिपेंट्स एक अभवत्। Okay, one answer here, two answers here. पञ्चजनाः वा? अधुना पर्यन्तं कोऽपि न लॉगिन् कृतवान् अथवा कृतवती। कोऽपि बाधा नास्ति। अग्रे गच्छामः। पञ्चजनाः एव प्रयासम्। उत्तरम् अस्ति, if I'm not wrong. Oh, sorry. उत्तरं नास्ति वा? This is the answer. Lily, yeah. Padma is lotus. So Kumuda is, I will tell you. Lily or lotus? It is a lily which has different colors. It can be blue, it can be pink. Those are Kumuda. Astu, agre gachhama. It means lily only, not lotus. It's a water lily basically. Dhatura pushpam kutra asti? I think that is the national flower of Sri Lanka. Dhatura va? Yeah, water lily. Dhatura? Mahindran Mode, Dhatura va Kumuda va? अहं संस्कृतं न जानामि, इंग्लिश water lily एव. Water lily is okay, makes sense. Buddha karanena खलु? Gautam Buddha. कमलपुष्पं किल. It's a lotus. कमलपुष्पं भिन्नः. Lotus, no? It's lily. It means lily. Because Lakshmi is called Kumudavalli, so I thought that's lotus. See the one under the Mysore Mallige string? First and second row. By the way, answer is purple, yellow, white. Answer for Dhatura is this. Yeah, that's Dhatura, yes. It's poisonous. Vishapurna pushpam. Shaiva sadhayam upyujya. Champaka pushpam kutra asti iti chinotu. अस्तु, एतदेव चम्पकपुष्पम्। अग्रे गच्छामः। The yellow one or the white one? Yellow one. It comes in multiple colors. Very fragrant. द्रोणपुष्पी कुत्र अस्ति इति चिनोतु। द्रोणपुष्पी। Only 1% tried. I didn't get the next slide. You didn't get the next slide? What is visible? No, it's the same pictures, but the question has changed, Mahoday. Drona Pushpi. Okay. So, correct answer is this one. Which one? The top left. English name yellow. 3-1. Not yellow. The top left. Oh, the white one. तस्य English name किं महोदय? It's a Sri Lankan
I forgot. I will share it after this. I stop sharing. I अस्तु will share it. हाँ, अस्तु विस्मृतवान्, अहं शेर् करोमि. ओके. अर्क अर्कपुष्पं कुत्र अस्ति? त्रयः जनाः एव प्रयासं कृतवन्तः. चत्वारः जनाः एव वा? अहम् उत्तरं ददामि वा? वदामि वा? हाँ. अस्तु, अर्कपुष्पम् एतत्. अर्कपत्रम्, अर्कपुष्पम्, एतत् सर्वं तु down left, right? हाँ, Bottom was करेक्ट् left. करेक्ट् करेक्ट्. समीचीनं मालती महोदय. Which one? एवम्, एतत् This. दृश्यते वा? No. मम कर्सर् न दृश्यते वा? मम No. निर्देशकः? No. दृश्यते See the bottom Which one? left, na left. Oh. That's for Ganpati you use, no? Yeah. थर्ड रो फर्स्ट वन वा? थर्ड रो फर्स्ट वन. आम्. अस्तु, अस्तु. अग्रे गच्छामः. सेवन्तिका कुत्र अस्ति इति चिनोतु. त्रयः जनाः उत्तरं दत्तवन्तः. सुलभः अस्ति. परन्तु त्रयः जनाः एव प्रयासं कृतवन्तः. महीन्द्रन् महोदय, भवान् दत्तवान् वा उत्तरं? काव्या महोदय? आम् अहं दत्तवती. अस्तु, अग्रे गच्छामः. आम्, एतत् समीचीनम् उत्तरम्. एतत् चित्रं सेवन्तिका पुष्पस्य चित्रम् अस्ति. मालतीलता कुत्र अस्ति? अहं पूर्वमेव मालती कुत्र अस्ति इति लिखितवान्, परन्तु तस्मात् अनन्तरं अहं चिन्तितवान् परिहास्यम् अवश्यं जनाः कुर्मः इति अहं मालतीलता इति लिखितवान्. ओ, नमस्ते श्रवण महोदय, श्रूयते वा? श्रूयते वा श्रवण महोदय? नमो नमः. श्रवण महोदय, अस्तु, अग्रे गच्छामः. समीचीनम् उत्तरम् एतत् अस्ति. नमिता महोदय, दृश्यते वा मम निर्देशकः कुत्र अस्ति इति? न. सेकेंड रो प्रथमचित्रम्. न महोदय, श्रवण महोदय, भवतः ध्वनिः न श्रूयते. अग्रे गच्छामः. उत्पलपुष्पं कुत्र अस्ति? उत्पलपुष्पं. द्वौ जनौ एव, त्रयः जनाः, चत्वारः, पञ्चजनाः. श्रवण महोदय, भवान् कृपया menti.com गत्वा 3429348 नुदतु कृपया. भवान् अपि भागं वोढुं शक्नोति. अस्तु, उत्तरमस्ति एतत् चित्रं. थर्ड रो तृतीयचित्रम्. I'll say vritti, right? So vritti is line. तृतीय वृत्त्यां तृतीयचित्रम्.
अस्तु शङ्खपुष्पं कुत्र अस्ति इति चिनोतु Easy. easy is relative महोदय I think all will know, right? It's the same in all languages, I suppose. अस्तु पञ्चजनाः प्रयासं कृतवन्तः अतः अहम् उत्तरं ददामि अस्मिन् चित्रे अस्य चित्रं समीचीनं द्वितीयवृत्ते चित्रं समीचीनम् उत्तरम् अस्ति अग्रे गच्छामः जपपुष्पं कुत्र अस्ति इति चिनोतु जपपुष्पं त्रयः जनाः जपपुष्पम् एतत् पुष्पम् एतत् चित्रमस्ति खलु जपपुष्पम् अस्ति करवीरः अथवा अरळि कुत्र अस्ति इति चिनोतु चत्वारः जनाः पञ्च श्रवण महोदय श्रूयते वा अस्तु समीचीनम् उत्तरम् अस्ति एतत् चित्रं द्वितीयवृत्ते द्वितीयचित्रं प्रथमवृत्ते द्वितीयचित्रमस्ति अर्कः पुष्पं पूर्वमेव नो न श्रवण महोदय न श्रूयते मन्दारपुष्पं कुत्र अस्ति इति चिनोतु चत्वारः जनाः पञ्चजनाः अस्तु समीचीनम् उत्तरमस्ति प्रथमवृत्त्याः प्रथमचित्रं श्वेतवर्ण पुष्पं दृश्यते खलु तदेव मन्दारपुष्पम् अग्रे गच्छामः न नान्दा का सिस्टर इन लॉ वा भ्रातृजाया वा मातामही वा तात वा मल्टिपल चॉइस अस्ति Hello, am I audible now? श्रूयते महोदय कृपया menti.com गत्वा 34293418 Okay. 3429 3418. हाँ 34293418 Okay. ओके अष्टजनाः सन्ति श्रवण महोदय भवान् अपि प्रयासं करोतु Okay. What's the question here? Nanantaka. Nanantaka. What is this? Who's Could you Nananda? just explain? Yeah. So I'll tell you the answer. It is sister-in-law or bhratrajaya. Both are correct answers. So agre gachamah. Okay. Because I don't have a background about No this problem. story. So actually this is like a summary. So these are some terms which we came up over the course of 1 year. So not everyone will remember. That's not an issue. Okay. Okay. Question 2 of 8. 7 players are ready. Okay. No results yet. Karambuja nama kim? This is also multi-choice if I'm not wrong.
pomegranate, I think. Huh? Is it pomegranate? Whatever you think is answer, you put it. That okay. Are you able to put more than one, or is it only asking you to put? It is asking for more than one. Okay. Should. 5 people have attempted. Should I tell the answer? अवश्यम्. So we had actually discussed this. Karambuja can mean one with strong arms. It can also mean pomegranate. Oh, okay. Both are correct. Okay. Why is it pomegranate? Karambuja. Buja is a hand, so strong. Maybe the tree is like that. I don't know. I'm not sure. Karambuja. No, it's not Bhuja. It's not Bhuja Mahoday. It's Ambuja. Ambuja. So it's different. It's not shoulders, not arms. Okay. It is in Vatapi Ganapatim also it comes. Okay. Right? Yes, I'm sure we discussed it in some shloka or stotra. Namita Mahoday, kimapi vaktum ichchati? aham chintayami, it means one who holds lotus. Ambuja means lotus. So one who holds lotus. Interesting. Possible. In their hands. Karambuja Pasva Bijapuram. Kim abhavat aham na janami. Something is wrong. Actually, leaderboard should have shown. See, actually here you should see some results, but something has gone wrong. Okay, no problem. Oh, ho, I'm so sorry. I think I am not pressing the enter button. My bad. Shamyatam, aham prathama varam karomi. So Karambuja anantaram, let's try this. Enter. Finally. I'm so sorry, guys. Shamyatam. Neerasah nama kim? Mahodaya, Ah, Karambuja means there I is. selected it. Okay. you select, you have to wait for others and the timer to end. Okay, very good. People were paying attention. Hopefully it is not because Samyak Khalu is boring. All right. Neerasaha nama boring. We had discussed this. I remember Seema Mahoday only was the one who told the meaning. So Jamita api. Jamita api, you had mentioned, but okay. Kavya Mahoday, whose room? That can't be me. It's me. Okay. You just gave a name, I took it, that's all. Okay. Kavya Mahoday, very good. She's in the lead. Astu, agre gachamah. Question 4. Enter. Paschatapah nama kim? Regret. I submitted it. Isn't You have to wait, Mahoday. Actually, there's a set timer. all right. Okay. Astu. Gachamah. Oh, where is my name? Is it only Nicholas Khan kaha asti? Only toppers, huh? षड्जनाः सन्ति खलु? अहं भागं न करोमि. अहं भागं न करोमि. भवतः नाम? मम नाम नास्ति. नास्ति वा? भवतः नाम किं? श्रवणः. न क्विज़् प्रश्नमञ्चे अपि श्रवणः एव वा? Okay. You have to choose a character, is it? Okay. भवान् न कृतवान् वा? न कृतवान्. अतः एव प्रायशः भवान् एव निक्लौस् इति अहं चिन्तयामि.
ओ पुनः अहं विस्मृतवान्. एंटर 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 एंटर. अकस्मात् नाम किम्? Oh, I closed it. भवान् अकस्मात् उत्तरं दोषेण दत्तवान् वा? No, I प्रमादेन closed कृतं दृश्यते. You didn't respond. Oh. Suddenly. अस्तु. अग्रे. ओ सीमा महोदय अग्रे गतवती. ओके. Because she chose vroom. अस्तु. तूष्णीं नाम किम्? Tushni. Very good. 5 people got it right. पञ्चजनाः उत्तमं कृतवन्तः प्रयासम्. हार्ट् स्टॉर्म कः? हृदय हृदयस्य चक्रव्यूह न. ओ क्षम्यताम् अहं अस्तु. प्रतिभूः नाम किम्? अत्र केचन जनाः प्रायशः न जानन्ति, परन्तु वयं पूर्वं प्रतिभूः कः नाम नाटकं सम्पूर्णं how to say completed सम्पूर्णं कृतवन्तः. अतः अहं प्रतिभूः इति किम् इति पृच्छामि. द्वयोः उत्तरं सम्यक् अस्ति. Someone chose the character. Go to the story. वरुण महोदय. हाँ. प्रतिभूः इत्युक्ते श्योरिटी सिक्योरिटी द्वयोः भवितुमर्हति. हाँ, actually it is 3 answers are correct. Bail is also correct, surety is also correct, security is also correct. All of you are the winners, don't worry. Except the one who selected Suruchi. Oh. Okay. Oh. अग्रे गच्छामः. स्यन्दन नाम किम्? अहं कतिवारम् अस्मिन् शब्दस्य उपयोगं कृतवान्? अस्य शब्दस्य उपयोगम् अहं कृतवान्. I think it's multiple choice. It should be allowing you multiple answers. Okay. In reality, all 4 answers are correct. Syandana is anything that flows. So it's water, it's wind, it's air. It can also be used for video recording. So I often put Sandana recording link. So it is a recording, anything that's flowing. Astu. स्नुषा का? मार्जालस्य मुखं दृष्टं तस्मिन् नाटके अस्ति. स्नुषा.
डाटर् इन् ला उत्तमम् अस्ति, समीचीनम् उत्तरम् अस्ति। अस्तु, अधुना कः अग्रे गच्छति इति ओ, मालती महोदय। Because of Snusha. अस्तु, परन्तु व्रूम् अधुनापि व्रूम् व्रूम् करोति। एंटर करोमि अहम्। वञ्चित नाम किम्? वेरी गुड, उत्तमम्, अग्रे गच्छामः। काव्य महोदय पुनः अग्रे आगच्छति। ओ नो, भ्रूमेव। ओके, फ्लुएंटली शब्दः संस्कृतं भाषायां, संस्कृतभाषायां किम् अस्ति? इट्स् मल्टिपल चॉइस इफ आई एम नॉट रॉन्ग। द्वौ जनौ एव उत्तरं दत्तवन्तौ। त्रयः जनाः, पञ्चजनाः। अस्तु, समीचीनम् उत्तरम् अस्ति, अस्खलितया अथवा सुप्रवाहेन। राइडिंग इन संस्कृतम् परारोहः, उपवाहः, उद्वहनः, अपूपः। चत्वारः जनाः एव उत्तरं दत्तवन्तः, पञ्चजनाः। वास्तविकतया वरारोहः, उपवाहः, उद्वहनः, त्रयः शब्दाः समीचीनम्। आफ्टर अ लॉन्ग टाइम इन संस्कृतम, त्रयः जनाः एव, चत्वारः। चिरात् सम्यक् अस्ति। पराणयति अहं दृष्ट्वा वदामि यदि पराणयति अपि अस्ति वा न वा। न, चिरात् एव। प्लंडर इत्युक्ते संस्कृतशब्द भाषायां एतदपि मल्टिपल चॉइस अस्ति, मल्टिपल चॉइस अस्ति। त्रयः जनाः एव। लुण्ठनं, मोषति, मूषित, अवहारिक। ओके, actually all the answers are correct. Lunthanam api plunder. Lunthanam can also be in role. Lunthanam can also be role. It can also be plunder. Moshati, avaharika, mushita. Etat sarvani shabdani shabdaha. Etat sarvaha shabdaha. एतत् सर्वाणि शब्दानि वा? शब्दं तु नपुंसकलिङ्ग अपि वक्तुं शक्यते वा? सर्वाणि शब्दानि अहं दृष्ट्वा वदामि। ओके, एनीवे ऑल आर करेक्ट, ऑल 4 ऑप्शंस आर करेक्ट। डिस्पेयर इन संस्कृतम, चत्वारः जनाः।
I think all are correct, right? Except Mushita. Mushita, as we saw in the previous one, is for plunder. So Dainya is also despair, Vishada is also despair, Nirasha is also despair. Okay. Oh, Kavya Mode Punaha. No. Vroom! Seema Mode. ये धन्योस्मि करताडनम्. Vroom, vroom. धन्यवादाः अस्तु. सर्वेषां कृते धन्यवादाः भवान् प्रमादेन उत्तरं दत्तवन्तः अतः अहम् अग्रे वृं कृतवती अस्तु. अद्य अत्र एव स्थापयामः वा? अस्तु अवश्यम् पुनः अहं क्षमा ऐ वाण्ट् टु रिक्वेस्ट् अहं कृपया मां क्षमा करोतु. अहं प्रथमवारं मेण्टिमीटर् उपयोगं कृतवान्, अतः किञ्चित् केचन दोषाः अभवत्. क्षम्यताम्. अतः योर् एक्स्पीरियन्स् भवत्याः अथवा भवतः अनुभवः सम्यक् नासीत् चेत् कृपया क्षमां करोतु. चिन्ता मास्तु महोदय. हा, सीमा महोदय, भवती उत्तीर्णा खलु, अतः चिन्ता मास्तु इति उक्तवती. अस्तु, अत्र एव स्थापयामः. अग्रिमशनिवासरे वयं पुनर्न मिलामः. अहं महाराष्ट्र गमिष्यामि. अग्रिम शनिवासरे तदनन्तरं वयं पुनर्मिलामः. अस्तु, शुभरात्रि. धन्यवादः. शुभरात्रि. धन्यवादाः. शुभरात्रि सर्वे. Shubhraatri. Shubharatri.